ओम नित्याभूषा निगमशिरसां निस्समो तुंगवार्ता कांतो यस्याः कजविलुलितैः कामुको माल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चतां मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्री विष्णु चित्तो महान् भ्राता चेत् यदि शेखरः प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनयास्त्वदुक्तिसरसस्तन्येन संवर्धिताः गोदा देवी कथं त्वमन्यसुलभा साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्ट्वैव सर्वात्मनाम् प्रोक्तं स्वस्य जकीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमासे जनं चक्षुषो आनन्दस्य परम्परामनुगुणामारामशैलेषितुः तद्दोर्मध्यकिरीटकोटिघटितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवाङ्गोदामुदारां स्तुमः स्वोच्छिष्टमालिकाबन्धगन्धबन्धुरजिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृशा किञ्चनत्राणबद्धकङ्कणपाणये विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् श्रीमत्यै विष्णुचित्तार्यमनोनन्दनहेतवे नन्दनन्दनसुन्दर्यै गोदायै नित्यमङ्गलम् श्रीमते रम्यजामातुमुनीन्द्राय महात्मने श्रीरङ्गवासिने भूयान्नित्यश्रीर्नित्यमङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।